अथाष्टमोऽध्यायः। अथ ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु छैते स्वशुरेश्वरः तथा कोपपराधीन चेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामधिदेशः अद्य सर्वबलैर्दैत्याः खड्शीतिरुदायुधाः कम्बूनां चातुशीतिर्निर्यान्तो स्वबलैर्वृताः कोटिवीर्याणि 50 कुलानि वै शतं कुलानि धौम्राणां निर्गक्षन्तु ममाज्ञया कालकादौर्हृदा मौर्याः कालकेयस्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्भितः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यं मतिभीषणं ज्यासुनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानाद मतीव कृतवान् नृप घण्टास्वनेन तन्नाद अम्बिका चोपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तन्निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोसैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय शुरद्विषां भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरे वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्रशेखरविभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धिमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारं खड्गहस्त्याभिपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतिं तनुं नारसिंहेन सिंहस्य बिभ्रते सदृशं वपुः प्राप्ता तत्र सचाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा तथा परिविरिस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकां ततो देवी शरीरातो विनिष्क्रान्तातिभीषणा चण्डिका सत्तिरक्तुग्र शिवा सतनिनादिनी स चाह धूम्रजटिलं मीशानं पराजिता दूतत्वं गक्ष भगवन् पार्श्वं शुम्भन शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय सम्पस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं पर्यातपातालं यदि जीवितुमिक्षथ बलाबले पादत चेद्भवन्तो युद्धकाङ्क्षिणः तदा कक्षतु तृप्यन्तो मक्षिवाः पिसितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः स ख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमरसा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्तिर्विरिष्टभिः बवर्षुरुद्धतम्रास्तां देवी ममरारयः स च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिक्षेदलीलयाध्मात धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काले शूलपातविदारितान् खड्वाङ्गपोधिताश्चारीन् कुर्वती विचरत्तदा कमण्डलुजलाक्षेपा हतवीर्यान् हतौजसः ब्राह्मणी चाकरोत् शत्रून् येनेन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रियकुलिसपातेन शतसो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुद्रौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दष्ट्राङ्गक्षतवक्षसः वाराहमूर्त्यान्यपतश्चक्रेण च विदारिताः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान्
नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्याभिदूषिताः पेतुः पृथिव्यां पतितांश्च खादात् सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपाये विविधैर्नेसुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधिमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्तस्य शरीरतः समुत्पत्तति मेदिन्यां तत्प्रमाणस्तदासुरः जीवधे सा गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्वज्रेण रक्तबीजमताडयत् कुलशेनाः तस्याशु बहुशस्त्रावसोलितं समुत्तथुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषास्जातास्तद्वीर्यबलविक्रमाः ते चापि योधुस्तुत्र पुरुषा रक्तसम्भवाः समं मात्रभिरुत्रुग्रसत्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बबाह रक्तं पुस्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः कदया ताडयामास ऐन्द्रे तमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुद्रस्त्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महाशुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरे त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्या सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्य हतस्य बहुधा शक्तिशूलादिविर्भुवि पपात यो वै रक्तोघस्तेना सञ्छतसोऽसुराः तैश्चाश्रयाश्रिक्षं भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीक्षक्त्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य सोडितं ततो सा वा जघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशस्त्रावशोडितं यतस्तदस्तद्वक्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता ये स्या रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च सोडितं देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघान रक्तबीजं तं चामुण्डापीतसोडितं सा पपात महीपृष्ठे शस्त्रसङ्गसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततर्षे हस्तमतुलं वापुस्त्रिदशा नृपो तेषां मातृगढो जातो ननर्दाशृङ्मदोद्धतः श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधो नाम अष्टमो पुष्पः श्रीजगदम्बार्पणमस्तु।